अस्य श्री बुधस्तोत्र महामन्त्रस्य वसिष्ठ ऋषिः अनुष्टुप् बुधो देवता बुधप्रीत्यर्थे जपे विनियोगः। ध्यानम् भुजैश्चतुर्भिर्वरदाभयासि गदं वहन्तं सुमुखं प्रशान्तं पीतप्रभं चन्द्रसुतं सुरेढ्यं सिंहे निषण्णं बुधमाश्रयामि। पीताम्बरः पीतवपुः पीतध्वजरथस्थितः पीयूषरश्मितनयः पातु मां सर्वदा बुधः। सिंहवाहं सिद्धनुतं सौम्यं सौम्यगुणान्वितं सोमसूनुं सुराराध्यं सर्वदं सौम्यमाश्रये। बुधं बुद्धिप्रदातारं बाणबाणासनोज्ज्वलं भद्रपदं भीतिहरं भक्तपालनमाश्रये। आत्रेयगोत्रसञ्चारम् आश्रितार्थिनिवारणम् आदितेयकुलाराध्यम् आशुसिद्धिदमाश्रये। कलानिधिं तनूजातं करुणारसवारिधिं कल्याणदायिनं नित्यं कन्याराश्यधिपं भजे। मन्दस्मितमुखाम्भोजं मन्मथायुतसुन्दरं मिथुनाधीशमनघं मृगाङ्कतनयं भजे। चतुर्भुजं चारुरूपं चराचरजगत्प्रभुं चन्द्रखड्गधरं वन्दे चन्द्रग्रहतनूभवम्। पञ्चास्यवाहनगतं पञ्चपातकनाशनं पीतगन्धं पीतमाल्यं बुधं बुधनुतं भजे। बुधस्तोत्रमिदं गुह्यं वसिष्ठेनोदितं पुरा यः पठेत् शृणुयाद्वापि सर्वाभीष्टमवाप्नुयात्। इति बुधस्तोत्रं सम्पूर्णम्। अस्य श्री बुधस्तोत्र महामन्त्रस्य वसिष्ठ ऋषिः अनुष्टुप् बुधो देवता बुधप्रीत्यर्थे जपे विनियोगः। ध्यानम् भुजैश्चतुर्भिर्वरदाभयासि गदं वहन्तं सुमुखं प्रशान्तं पीतप्रभं चन्द्रसुतं सुरेढ्यं सिंहे निषण्णं बुधमाश्रयामि। पीताम्बरः पीतवपुः पीतध्वजरथस्थितः पीयूषरश्मितनयः पातु मां सर्वदा बुधः।
सिंहवाहं सिद्धनुतं सौम्यं सौम्यगुणान्वितं सोमसूनुं सुराराध्यं सर्वदं सौम्यमाश्रये बुधं बुद्धिप्रदातारं बाणबाणासनोज्ज्वलं भद्रपदं भीतिहरं भक्तपालनमाश्रये आत्रेयगोत्रसञ्चारम् आश्रितार्थिनिवारणम् आदितेयकुलाराध्यम् आशुसिद्धिदमाश्रये कलानिधिं तनूजातं करुणारसवारिधिं कल्याणदायिनं नित्यं कन्याराश्यधिपं भजे मन्दस्मितमुखाम्भोजं मन्मथायुतसुन्दरं मिथुनाधीशमनघं मृगाङ्कतनयं भजे चतुर्भुजं चारुरूपं चराचरजगत्प्रभुं चन्द्रखड्गधरं वन्दे चन्द्रग्रहतनूभवम् पञ्चास्यवाहनगतं पञ्चपातकनाशनं पीतगन्धं पीतमाल्यं बुधं बुधनुतं भजे बुधस्तोत्रमिदं गुह्यं वसिष्ठेनोदितं पुरा यः पठेत् शृणुयाद्वापि सर्वाभीष्टमवाप्नुयात् इति बुधस्तोत्रं सम्पूर्णम्। अस्य श्रीबुधस्तोत्रमहामन्त्रस्य वसिष्ठऋषिः अनुष्टुप् बुधो देवता बुधप्रीत्यर्थे जपे विनियोगः ध्यानम् भुजैश्चतुर्भिर्वरदाभयासि गदं वहन्तं सुमुखं प्रशान्तम् पीतप्रभं चन्द्रसुतं सुरेढ्यं सिंहे निषण्णं बुधमाश्रयामि। पीताम्बरः पीतवपुः पीतध्वजरथस्थितः पीयूषरश्मितनयः पातु मां सर्वदा बुधः। सिंहवाहं सिद्धनुतं सौम्यं सौम्यगुणान्वितं सोमसूनुं सुराराध्यं सर्वदं सौम्यमाश्रये बुधं बुद्धिप्रदातारं बाणबाणासनोज्ज्वलं भद्रपदं भीतिहरं भक्तपालनमाश्रये आत्रेयगोत्रसञ्चारम् आश्रितार्थिनिवारणम् आदितेयकुलाराध्यम् आशुसिद्धिदमाश्रये कलानिधिं तनूजातं करुणारसवारिधिं कल्याणदायिनं नित्यं कन्याराश्यधिपं भजे
मन्दस्मितमुखाम्भोजं मन्मथायुतसुन्दरं मिथुनाधीशमनघं मृगाङ्कतनयं भजे। चतुर्भुजं चारुरूपं चराचरजगत्प्रभुं चन्द्रखड्गधरं वन्दे चन्द्रग्रहतनूभवम्। पञ्चास्य वाहनगतं पञ्चपातकनाशनं पीतगन्धं पीतमाल्यं बुधं बुधनुतं भजे। बुधस्तोत्रमिदं गुह्यं वसिष्ठेनोदितं पुरा यः पठेत् शृणुयाद्वापि सर्वाभीष्टमवाप्नुयात्। इति बुधस्तोत्रं सम्पूर्णम्। अस्य श्रीबुधस्तोत्रमहामन्त्रस्य वसिष्ठऋषिः अनुष्टुप्-छन्दः। बुधो देवता बुधप्रीत्यर्थे जपे विनियोगः। ध्यानम् भुजैश्चतुर्भिर्वरदाभयासि गदं वहन्तं सुमुखं प्रशान्तं पीतप्रभं चन्द्रसुतं सुरेढ्यं सिंहे निषण्णं बुधमाश्रयामि। पीताम्बरः पीतवपुः पीतध्वजरथस्थितः पीयूषरश्मितनयः पातु मां सर्वदा बुधः। सिंहवाहं सिद्धनुतं सौम्यं सौम्यगुणान्वितं सोमसूनुं सुराराध्यं सर्वदं सौम्यमाश्रये। बुधं बुद्धिप्रदातारं बाणबाणासनोज्ज्वलं भद्रपदं भीतिहरं भक्तपालनमाश्रये। आत्रेयगोत्रसञ्चारम् आश्रितार्थिनिवारणम् आदितेयकुलाराध्यम् आशुसिद्धिदमाश्रये। कलानिधिं तनूजातं करुणारसवारिधिं कल्याणदायिनं नित्यं कन्याराश्यधिपं भजे। मन्दस्मितमुखाम्भोजं मन्मथायुतसुन्दरं मिथुनाधीशमनघं मृगाङ्कतनयं भजे। चतुर्भुजं चारुरूपं चराचरजगत्प्रभुं चन्द्रखड्गधरं वन्दे चन्द्रग्रहतनूभवम्। पञ्चास्य वाहनगतं पञ्चपातकनाशनं पीतगन्धं पीतमाल्यं बुधं बुधनुतं भजे। बुधस्तोत्रमिदं गुह्यं वसिष्ठेनोदितं पुरा यः पठेत् शृणुयाद्वापि सर्वाभीष्टमवाप्नुयात्।
इति बुधस्तोत्रं सम्पूर्णम्। अस्य श्री बुधस्तोत्रमहामन्त्रस्य वसिष्ठऋषिः अनुष्टुप् बुधो देवता बुधप्रीत्यर्थे जपे विनियोगः। ध्यानम् भुजैश्चतुर्भिर्वरदाभयासि गदं वहन्तं सुमुखं प्रशान्तं पीतप्रभं चन्द्रसुतं सुरेढ्यं सिंहे निषण्णं बुधमाश्रयामि। पीताम्बरः पीतवपुः पीतध्वजरथस्थितः पीयूषरश्मितनयः पातु मां सर्वदा बुधः। सिंहवाहं सिद्धनुतं सौम्यं सौम्यगुणान्वितं सोमसूनुं सुराराध्यं सर्वदं सौम्यमाश्रये। बुधं बुद्धिप्रदातारं बाणबाणासनोज्ज्वलं भद्रपदं भीतिहरं भक्तपालनमाश्रये। आत्रेयगोत्रसञ्चारम् आश्रितार्थिनिवारणम् आदितेयकुलाराध्यम् आशुसिद्धिदमाश्रये। कलानिधिं तनूजातं करुणारसवारिधिं कल्याणदायिनं नित्यं कन्याराश्यधिपं भजे। मन्दस्मितमुखाम्भोजं मन्मथायुतसुन्दरं मिथुनाधीशमनघं मृगाङ्कतनयं भजे। चतुर्भुजं चारुरूपं चराचरजगत्प्रभुं चन्द्रखड्गधरं वन्दे चन्द्रग्रहतनूभवम्। पञ्चास्य वाहनगतं पञ्चपातकनाशनं पीतगन्धं पीतमाल्यं बुधं बुधनुतं भजे। बुधस्तोत्रमिदं गुह्यं वसिष्ठेनोदितं पुरा यः पठेत् शृणुयाद्वापि सर्वाभीष्टमवाप्नुयात्। इति बुधस्तोत्रं सम्पूर्णम्। अस्य श्री बुधस्तोत्रमहामन्त्रस्य वसिष्ठऋषिः अनुष्टुप् बुधो देवता बुधप्रीत्यर्थे जपे विनियोगः। ध्यानम् भुजैश्चतुर्भिर्वरदाभयासि गदं वहन्तं सुमुखं प्रशान्तं पीतप्रभं चन्द्रसुतं सुरेढ्यं सिंहे निषण्णं बुधमाश्रयामि।
पीताम्बरः पीतवपुः पीतध्वजरथस्थितः पीयूषरश्मितनयः पातु मां सर्वदा बुधः। सिंहवाहं सिद्धनुतं सौम्यं सौम्यगुणान्वितं सोमसूनुं सुराराध्यं सर्वदं सौम्यमाश्रये। बुधं बुद्धिप्रदातारं बाणबाणासनोज्ज्वलं भद्रपदं भीतिहरं भक्तपालनमाश्रये। आत्रेयगोत्रसञ्चारम् आश्रितार्थिनिवारणम् आदितेयकुलाराध्यम् आशुसिद्धिदमाश्रये। कलानिधिं तनूजातं करुणारसवारिधिं कल्याणदायिनं नित्यं कन्याराश्यधिपं भजे। मन्दस्मितमुखाम्भोजं मन्मथायुतसुन्दरं मिथुनाधीशमनघं मृगाङ्कतनयं भजे। चतुर्भुजं चारुरूपं चराचरजगत्प्रभुं चन्द्रखड्गधरं वन्दे चन्द्रग्रहतनूभवम्। पञ्चास्यवाहनगतं पञ्चपातकनाशनं पीतगन्धं पीतमाल्यं बुधं बुधनुतं भजे। बुधस्तोत्रमिदं गुह्यं वसिष्ठेनोदितं पुरा यः पठेत् शृणुयाद्वापि सर्वाभीष्टमवाप्नुयात्। इति बुधस्तोत्रं सम्पूर्णम्। अस्य श्रीबुधस्तोत्रमहामन्त्रस्य वसिष्ठऋषिः अनुष्टुप्-छन्दः। बुधो देवता बुधप्रीत्यर्थे जपे विनियोगः। ध्यानम् भुजैश्चतुर्भिर्वरदाभयासि गदं वहन्तं सुमुखं प्रशान्तं पीतप्रभं चन्द्रसुतं सुरेढ्यं सिंहे निषण्णं बुधमाश्रयामि। पीताम्बरः पीतवपुः पीतध्वजरथस्थितः पीयूषरश्मितनयः पातु मां सर्वदा बुधः। सिंहवाहं सिद्धनुतं सौम्यं सौम्यगुणान्वितं सोमसूनुं सुराराध्यं सर्वदं सौम्यमाश्रये। बुधं बुद्धिप्रदातारं बाणबाणासनोज्ज्वलं भद्रपदं भीतिहरं भक्तपालनमाश्रये। आत्रेयगोत्रसञ्चारम् आश्रितार्थिनिवारणम् आदितेयकुलाराध्यम् आशुसिद्धिदमाश्रये।
कलानिधिं तनूजातं करुणारसवारिधिं कल्याणदायिनं नित्यं कन्याराश्यधिपं भजे। मन्दस्मितमुखाम्भोजं मन्मथायुतसुन्दरं मिथुनाधीशमनघं मृगाङ्कतनयं भजे। चतुर्भुजं चारुरूपं चराचरजगत्प्रभुं चन्द्रखड्गधरं वन्दे चन्द्रग्रहतनूभवम्। पञ्चास्य वाहनगतं पञ्चपातकनाशनं पीतगन्धं पीतमाल्यं बुधं बुधनुतं भजे। बुधस्तोत्रमिदं गुह्यं वसिष्ठेनोदितं पुरा यः पठेत् शृणुयाद्वापि सर्वाभीष्टमवाप्नुयात्। इति बुधस्तोत्रं सम्पूर्णम्। अस्य श्रीबुधस्तोत्रमहामन्त्रस्य वसिष्ठऋषिः अनुष्टुप् बुधो देवता बुधप्रीत्यर्थे जपे विनियोगः। ध्यानम् भुजैश्चतुर्भिर्वरदाभयासि गदं वहन्तं सुमुखं प्रशान्तं पीतप्रभं चन्द्रसुतं सुरेढ्यं सिंहे निषण्णं बुधमाश्रयामि। पीताम्बरः पीतवपुः पीतध्वजरथस्थितः पीयूषरश्मितनयः पातु मां सर्वदा बुधः। सिंहवाहं सिद्धनुतं सौम्यं सौम्यगुणान्वितं सोमसूनुं सुराराध्यं सर्वदं सौम्यमाश्रये। बुधं बुद्धिप्रदातारं बाणबाणासनोज्ज्वलं भद्रपदं भीतिहरं भक्तपालनमाश्रये। आत्रेयगोत्रसञ्चारम् आश्रितार्थिनिवारणम् आदितेयकुलाराध्यम् आशुसिद्धिदमाश्रये। कलानिधिं तनूजातं करुणारसवारिधिं कल्याणदायिनं नित्यं कन्याराश्यधिपं भजे। मन्दस्मितमुखाम्भोजं मन्मथायुतसुन्दरं मिथुनाधीशमनघं मृगाङ्कतनयं भजे। चतुर्भुजं चारुरूपं चराचरजगत्प्रभुं चन्द्रखड्गधरं वन्दे चन्द्रग्रहतनूभवम्। पञ्चास्य वाहनगतं पञ्चपातकनाशनं पीतगन्धं पीतमाल्यं बुधं बुधनुतं भजे। बुधस्तोत्रमिदं गुह्यं
वसिष्ठेनोदितं पुरा यः पठेत् शृणुयाद्वापि सर्वाभीष्टमवाप्नुयात् इति बुधस्तोत्रं सम्पूर्णम्। अस्य श्रीबुधस्तोत्रमहामन्त्रस्य वसिष्ठऋषिः अनुष्टुप्-छन्दः। बुधो देवता बुधप्रीत्यर्थे जपे विनियोगः। ध्यानम् भुजैश्चतुर्भिर्वरदाभयासि गदं वहन्तं सुमुखं प्रशान्तं पीतप्रभं चन्द्रसुतं सुरेढ्यं सिंहे निषण्णं बुधमाश्रयामि। पीताम्बरः पीतवपुः पीतध्वजरथस्थितः पीयूषरश्मितनयः पातु मां सर्वदा बुधः। सिंहवाहं सिद्धनुतं सौम्यं सौम्यगुणान्वितं सोमसूनुं सुराराध्यं सर्वदं सौम्यमाश्रये। बुधं बुद्धिप्रदातारं बाणबाणासनोज्ज्वलं भद्रपदं भीतिहरं भक्तपालनमाश्रये। आत्रेयगोत्रसञ्चारम् आश्रितार्थिनिवारणम् आदितेयकुलाराध्यम् आशुसिद्धिदमाश्रये। कलानिधिं तनूजातं करुणारसवारिधिं कल्याणदायिनं नित्यं कन्याराश्यधिपं भजे। मन्दस्मितमुखाम्भोजं मन्मथायुतसुन्दरं मिथुनाधीशमनघं मृगाङ्कतनयं भजे। चतुर्भुजं चारुरूपं चराचरजगत्प्रभुं चन्द्रखड्गधरं वन्दे चन्द्रग्रहतनूभवम्। पञ्चास्य वाहनगतं पञ्चपातकनाशनं पीतगन्धं पीतमाल्यं बुधं बुधनुतं भजे। बुधस्तोत्रमिदं गुह्यं वसिष्ठेनोदितं पुरा यः पठेत् शृणुयाद्वापि सर्वाभीष्टमवाप्नुयात् इति बुधस्तोत्रं सम्पूर्णम्।